श्री गुरुभ्यो नमः। कारक प्रकरणस्थं कर्तुरी ईप्सिततमं कर्म इति सूत्रं विचारयामः। कर्तुरी ईप्सिततमं कर्म इत्यनेन सूत्रेण कर्मसंज्ञा विधीयते। पुनः अत्र कारके इति सूत्रस्य अधिकारो भवति। ईप्सिततमम् इति यत् पदमस्ति तद् कर्मपदस्य विशेषणमस्ति। कर्म कतिविधं भवति इति अस्माभिः इदानीं ज्ञायते। भर्तृहरिणा स्वकारिकायाम् उक्तमस्ति यत् निर्वर्त्यञ्च विकार्यञ्च प्राप्यञ्चेति त्रिधा मतं तच्चेप्सिततमं कर्म चतुर्धा अन्यत्तु कल्पितम्। औदासीन्येन यत् प्राप्यं यच्च कर्तुरनीप्सितं संज्ञान्तरैरनाख्यातं यद् यच्चाप्यन्यपूर्वकम् इति। अत्र निर्वर्त्यं कर्म, विकार्यं कर्म, प्राप्य कर्म, एतत् ईप्सिततमम् एव कर्म अस्ति। तत् त्रिधामकम् अस्ति। अत्र उदाहरणेन वयं ज्ञातुं शक्नुमः। अत्र त्रीणि उदाहरणानि इदानीम् अत्र अस्माभिः अवलोक्यन्ते। तत्र प्रथमम् उदाहरणं भवति निर्वर्त्यं कर्म इत्यस्य देवदत्तः कुम्भं करोति इत्युक्ते कुम्भं करोति इत्यत्र निर्वर्त्यं कर्म इति अस्ति। वस्तुतः व्यापारात् प्राक् किमपि नासीत्, तत्र तेन कुम्भः तत्र क्रियते, अतः निर्वर्त्यं कर्म इति अस्माभिः विज्ञातुं शक्यते। द्वितीयं कर्म भवति विकार्यं। देवदत्तः ओदनं पचति। अत्र ओदनं कैः क्रियते? तण्डुलैः क्रियते। इत्युक्ते तत्र तण्डुलानां विकृतं रूपं भवति, अतः विकार्यं कर्म इति अस्माभिः ज्ञायते। तृतीयं भवति प्राप्यं कर्म। देवदत्तः चित्रं पश्यति इत्यत्र प्राप्यकर्मणः इदम् उदाहरणम् अस्ति। वस्तुतः अत्र त्रीणि अपि कर्मपदानि ईप्सिततमत्वेन एव परिगणितानि सन्ति, किन्तु अत्र त्रिधा ईप्सिततमत्वं वर्णितम् अस्ति। तत्र अस्माभिः अनेन चित्रमाध्यमेन अपि द्रष्टुं शक्यते। घटं करोति, सुवर्णेन कुण्डलं करोति, घटं पश्यति। एतानि त्रीणि अपि उदाहरणानि निर्वर्त्यं कर्म, विकार्यं कर्म, प्राप्यं कर्म, एतेषां त्रयाणामपि उदाहरणानि सन्ति। अन्यविधानि यानि कर्माणि सन्ति तेषाम् उदाहरणानि अपि अस्माभिः द्रष्टुं शक्यन्ते। इदानीं सूत्रं वयं विचारयामः। सूत्रमस्ति कर्तुरी ईप्सिततमं कर्म। कर्तुः इति अत्र षष्ठ्यन्तं पदम्, ईप्सिततमम् इति प्रथमैकवचनं पदं, कर्म इति प्रथमैकवचनं पदम्। अत्र कारके इति सूत्रस्य अधिकारो भवति। अत्र कारके इति अनुवृत्तं प्रथमया विपरिणम्यते, येन कर्मकारकं, करणकारकं, सम्प्रदानकारकम् इति अस्माभिः वक्तुं शक्यते। एवं प्रकारेण कर्तुरी ईप्सिततमं कर्म इति सूत्रस्य पदच्छेदः अस्माभिः क्रियते। कारके आकडारादेका संज्ञा इति उभयोः अत्र अनुवृत्तिः अस्माभिः स्वीक्रियते। अत्र कर्तुरी ईप्सिततमं कर्म इत्यस्मिन् सूत्रे ये पदार्थाः वर्णिताः सन्ति तेषां विषये वयम् अत्र किञ्चित् विचारयामः। ईप्सिततमम् इत्यत्र आप्तुम् इष्यमाणम् ईप्सितम्। ईप्सितम् इत्यस्य परिभाषा भवति आप्तुम् इष्यमाणम् ईप्सितम्। अत्र इष्टम् इति पदं युक्तं नास्ति। वस्तुतः आप्तृव्याप्तौ अस्मात् सन्नन्तात् त प्रत्ययो भवति वर्तमाने। मतिबुद्धिपूजार्थेभ्यश्च इत्यनेन सूत्रेण अत्र त प्रत्ययः क्रियते। अत्र सूत्रे पदद्वयमस्ति मति बुद्धिश्च, किन्तु मति इत्यस्य अर्थो भवति इच्छा, बुद्धेः पृथक् ग्रहणात् इति अत्र तत्र टीकाकारेण उल्लिखितम् अस्ति। पुनः ईप्सित् इति पदस्य सिद्ध्यनन्तरम् अतिशयेन ईप्सितम् ईप्सिततमम् इति रूपं भवति। तत्र अतिशायने तमप् इष्टनौ इत्यनेन सूत्रेण अत्र तमप् प्रत्यये कृते सति ईप्सिततमम् इति पदं सिद्ध्यति। पुनः त प्रत्ययोपात्तं वर्तमानत्वं तु न विवक्षितम्। तत्र कटं करोति, कटं करिष्यति, कटं कृतवान्, अत्र त्रिष्वपि कालेषु अत्र
कर्मसंज्ञा अपेक्षिता अस्ति। अतः केवलं वर्तमानकाले क्ता प्रत्ययः अपेक्षितः नास्ति इत्युक्ते विवक्षितं नास्ति। पुनः कर्तुः इति पदस्य ग्रहणं किमर्थम्? अत्र पदार्थः विवच्यते धातु उपात्त व्यापाराश्रयः कर्ता। ईप्सित शब्दे वर्तमाने त प्रत्ययः तस्य च वर्तमाने इति कर्तरी षष्ठी भवति। पुनः क्रियायां स्वतन्त्रः धातु उपात्त व्यापाराश्रयः कर्ता। तदानीं सूत्रे अपि उक्तमस्ति स्वतन्त्रः कर्ता इति। तो क्रियायां स्वतन्त्रः यो हि भवति सः कर्ता इति। अत्र सूत्रस्य सिद्धिः कथं क्रियते? कारके इत्यस्य अधिकारः। पुनः अत्र प्रश्नः उदेति केन आप्तुम् इति आकांक्षायां कर्तरी विशेषणीभूत व्यापारेण इत्यर्थः। पुनः लक्षणं क्रियते कदत्रा स्वनिष्ठ व्यापार प्रयोज्य फलेन सम्बन्धुम् इष्यमाणं कर्म इति कर्म इति पदस्य लक्षणम् अत्र समन्वयति। पुनः अत्र लक्षणं कथं समन्वयति? देवदत्तः तण्डुलं पचति, बालकः ग्रामं गच्छति, माता पुत्रं पश्यति इति त्रीणि उदाहरणानि अत्र अस्माभिः द्रष्टुं शक्यन्ते। तत्र लक्षणसमन्वयः कथं क्रियते? देवदत्तः तण्डुलं पचति इत्यत्र स्वं कर्ता देवदत्तः, तन्निष्ठः व्यापारः, विक्लित्यानुकूलव्यापारः, तत्प्रयोज्यं फलं विक्लित्तिः, तेन सम्बद्धुम् इष्यमाणं विक्लित्याश्रयत्वेन इष्यमाणं तण्डुलम्। अतः तण्डुलानां कर्मत्वं विक्लित्याश्रयत्वेन इष्यमाणं यदस्ति तण्डुलम् अतः तण्डुलानाम् अत्र कर्मत्वं भवति। इत्युक्ते तण्डुलानां कर्मसंज्ञा भवति। अतः देवदत्तः ओदनं पचति इति अत्र यो हि विकार्यं कर्म अस्ति अतः तत्र ओदनम् इत्यस्य कर्तुरी ईप्सिततमं कर्म इत्यनेन सूत्रेण कर्मसंज्ञा अस्माभिः विधीयते। पुनः एतस्य सूत्रस्य अर्थः कौमुदीकारेण कथं कृतमस्ति? कर्तुः क्रियया आप्तुम् इष्टतमं कारकं कर्मसंज्ञं स्यात्। तत्र सूत्रे कर्तुः किम् इति पृष्टे सति उत्तरं दीयते देवदत्तः मासेषु अश्वं बध्नाति। अत्र चित्रमाध्यमेन वयम् अत्र अवलोकयितुं शक्नुमः। कश्चन देवदत्तः मासेषु अश्वं बध्नाति। अत्र कर्ता देवदत्तः सः किं करोति? बन्धनक्रिया द्वारा अश्वं किं करोति? मासेषु बध्नाति। अतः देवदत्तस्य इष्टतमः भवति अश्वः। अतः अश्वपदार्थस्य अत्र कर्मसंज्ञा भवति। किन्तु कर्मणः ईप्सिताः मासाः इत्युक्ते अत्र अश्वपदार्थस्य ईप्सिताः मासाः सन्ति, किन्तु मासपदार्थस्य अत्र कर्मसंज्ञा न भवति। यतोहि अत्र कर्तुः क्रियया आप्तुम् इष्टतमं कारकं तस्यैव कर्मसंज्ञा भवति। अतः कर्तुः क्रियया अत्र अश्वस्य बन्धनं क्रियते। अतः अश्व इति पदार्थे अत्र कर्मसंज्ञा क्रियते, न तु मासपदार्थे। अतः मासेषु इत्यत्र कर्मसंज्ञा न स्यात्। तदर्थम् अत्र कर्तुः इति पदं योजितम् अस्ति। पुनः ईप्सिततमम् इति किम् इति प्रश्ने कृते सति पयसा ओदनं भुङ्क्ते। वस्तुतः देवदत्तः ओदनं भुङ्क्ते, पयः अपि भुङ्क्ते, किन्तु तत्र भुङ्क्ते इत्युक्ते गलविलसंयोगव्यापारः। अत्र पयसा ओदनं भुङ्क्ते इत्यस्य अर्थः भवति अत्र देवदत्तस्य ओदनम् ईप्सिततममस्ति, पयः अपि ईप्सितमस्ति, किन्तु ईप्सिततमं नास्ति। अतः ईप्सिततमस्यैव अत्र कर्मसंज्ञा क्रियते। अतः पयसा इत्यत्र साधकतमं करणम् इत्यनेन सूत्रेण करणसंज्ञा क्रियते, न तु कर्मसंज्ञा। अतः ईप्सिततमम् इति पदं न योज्यते चेत् पयसा इत्यत्रापि पयः इति पदं स्यात्, तन्न तत् मा भूत्। एतदर्थम् अत्र ईप्सिततमम् इति पदं गृहीतम् अस्ति। अत्र चित्रेणापि वयम् अनुमातुं शक्नुमः। पुनः कर्मेत्यनुवृत्तौ पुनः कर्मग्रहणं किमर्थम्? एतस्मात् प्राक् अधिसिंहस्थासां कर्म इत्यत्र कर्मपदम् उपात्तम् अस्ति, किन्तु तत्र आधारस्यापि कर्मसंज्ञा, आधारस्य कर्मसंज्ञा भवति। अतः तस्मिन् सूत्रे
आधारस्यापि कर्मसंज्ञा भवति। यदि कर्म इत्यस्य अनुवृत्तिः क्रियते चेत् आधारपदस्यापि अत्र अनुवृत्तिः भविष्यति। तेन किं भविष्यति? अत्र आधारपदस्य निवृत्त्यर्थं कर्मग्रहणं कृतमस्ति। यथा गेहं प्रविशति इत्यत्र कर्मसंज्ञा अपि भवति, तस्य आधारत्वमपि अस्ति। अत्र तु कर्मसंज्ञा भविष्यति, किन्तु जलं पिब इत्यत्र कर्मसंज्ञा नहीं भविष्यति यदि कर्मविति पदस्य योजनं नैव क्रियते। अतः कर्मसंज्ञा बोधनाय कर्मपदस्य ग्रहणं भवति। अनेन को बोधः जायते? उच्यते सर्वत्र कारकद्वितीयया फलाश्रयत्वेन बोधः। श्रवणमात्रेण ईप्सानीप्सयोः भानं न भवति। राजा विषं भुङ्क्ते, राजा बोधनं भुङ्क्ते। अत्र प्राज्ञः किम् इष्टं किं वा अनिष्टम् इति अस्माभिः ज्ञातुं न शक्यते, किन्तु पदं दृष्ट्वा तत्रैव अस्माभिः निर्णयः कर्तव्यः भवति। अत्र ईप्सिततमम् अस्ति, अतः अत्र कर्मसंज्ञा विधेया अस्ति। अतः तत्र ईप्सानीप्सयोः भानं श्रवणमात्रेण न भवति। तत्तु किमस्ति? अनुभवगम्यं भवति। तर्हि कर्तुरी ईप्सितं कर्म इति कुतो न? यदि भानमेव नास्ति चेत् कर्तुरी ईप्सितम् एतावदेव सूत्रं स्यात्। तर्हि सूत्रकारेण उच्यते कर्तुः ईप्सितं कर्म इति कथनेन वारणार्थानाम् ईप्सितः इति सूत्रम् अपवादः स्यात्। अग्नेः माणवकं वारयति इत्यत्र माणवकपदस्य अपादानसंज्ञा मा भूत् तद्वारणाय ईप्सिततमम् इति पदं योजितम् अस्ति। तत्र प्रभृति विघातानुकूल व्यापारः इति वारयति इति क्रियाया तत्र पदस्य अर्थो भवति। पुनः ईप्सिततमयोः भेद संपादनं तमपः एव फलम् अस्ति। एवं प्रकारेण अस्माभिः ज्ञातुं शक्यते कर्तुरी ईप्सिततमं कर्म इत्यनेन सूत्रेण ईप्सिततमस्यैव कर्मसंज्ञा क्रियते। कर्मणि द्वितीया इत्यनेन सूत्रेण तत्र द्वितीया विभक्तेः विधानं क्रियते। एवं प्रकारेण वयं कर्तुरी ईप्सिततमं कर्म इति सूत्रं ज्ञातुं शक्नुमः। अत्र अनेके विषयाः शास्त्रकारैः चर्चिताः सन्ति, अतः तत्तत् स्थलेषु वयं तान् विषयान् द्रष्टुं शक्नुमः। नमस्काराः, धन्यवादाः।